षट्सप्ततिं स्वतंत्रता दिनोत्सवः आचर्यन्तः 1947 तमस्य वर्षस्य अगस्त मासस्य 15 दिनाङ्के भारतगणराज्यं स्वतन्त्रम् अभवत्। अस्मिन् दिवसे राष्ट्रपति राष्ट्रं सम्बोधितवान्। देशस्य प्रधानमन्त्री रक्तदुर्गे त्रिवर्णं ध्वजम् आरोहति। अतः अयं दिवसः स्वतन्त्रता दिवसः इति कथ्यते। स्वतन्त्रता सर्वेभ्यः प्राणिभ्यः प्रिया भवति। अत एव वयं सर्वे भारतीयाः इमम् उत्सवं प्रतिवर्षं सोल्लासं समायोजयन्ति। सासे वसते जय श्रीः इति कथ्यते। स्वतन्त्रता दिवसः